सुहृन् मित्रार्युदासीना सुहृन् मित्रार्युदासीना मध्यस्तद्वेष्य बन्धुषु मध्यस्तद्वेष्य बन्धुषु साधुष्वपि च पापेषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते समबुद्धिर्विशिष्यते सुहृन् मित्रार्युदासीन मध्यस्तद्वेष्य बन्धुषु सुहृन् मित्रार्युदासीन मध्यस्तद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते सुहृन् मित्रार्युदासीन मध्यस्तद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते सुहृन् मित्रार्युदासीन मध्यस्थद्वेष्य बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते सुहृदुलयन्दुनो మిత్రులయందును శత్రువులయందును ఉదాసీనులయందును మధ్యస్థులయందును ద్వేషింపదగిన వారియందును బంధువులయందును ధర్మాత్ములయందును పాపులయందును సమబుద్ధి కలిగి ఉండువాడు మిక్కిలి శ్రేష్ఠుడు.